ॐ सर्वेभ्यो देवी देवताभ्यो नमः। श्री सर्वारिष्ट निवारण स्तोत्रम्। ॐ गं गणपतये नमः। सर्वविघ्नविनाशाय सर्वारिष्टनिवारणाय सर्वसौख्यप्रदाय बालानां बुद्धिप्रदाय नानाप्रकारधनवाहनभूमिप्रदाय मनोवाञ्छितफलप्रदाय रक्षां कुरु कुरु स्वाहा। ॐ गुरवे नमः। ॐ श्रीकृष्णाय नमः। ॐ बलभद्राय नमः। ॐ श्रीरामाय नमः। ॐ हनुमते नमः। ॐ शिवाय नमः। ॐ जगन्नाथाय नमः। ॐ बद्रीनारायणाय नमः। ॐ श्री दुर्गादेव्यै नमः। ॐ सूर्याय नमः। ॐ चन्द्राय नमः। ॐ भौमाय नमः। ॐ बुधाय नमः। ॐ गुरवे नमः। ॐ भृगवे नमः। ॐ शनिश्चराय नमः। ॐ राहवे नमः। ॐ पुच्छानयकाय नमः। ॐ नवग्रह रक्षा कुरु कुरु नमः। ॐ मन्ये वरं हरिहरादय एव दृष्ट्वा द्रष्टेषु येषु हृदयस्थं त्वयं तोषमेति विविक्षतेन भवता भूयेन नान्या कस्मिन्मनोहरति नाथ भवान्तरेऽपि। ॐ नमो मणिभद्रे जय विजय पराजिते भद्रे लभ्यं कुरु कुरु स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सर्वविघ्नं शान्तं कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्री बटुकभैरवाय आपदुद्धारणाय महानश्यामस्वरूपाय दीर्घारिष्टविनाशाय नानाप्रकारभोगप्रदाय मम सर्वारिष्टं हन हन पच पच हर हर कच कच राजद्वारे जयं कुरु कुरु व्यवहारे लाभं वृद्धिं वृद्धिं रणे शत्रुन् विनाशय विनाशय पूर्णा आयुः कुरु कुरु स्त्री प्राप्तिं कुरु कुरु हुं फट् स्वाहा। ॐ नमो भगवते वासुदेवाय नमः। ॐ नमो भगवते विश्वमूर्तये नारायणाय श्रीपुरुषोत्तमाय रक्ष रक्ष युग्मदधिकं प्रत्यक्षं परोक्षं वा अजीर्णं पच पच विश्वमूर्तिकान् हन हन एकहनिकं द्वाहनिकं त्राहनिकं चतुर्हनिकं ज्वरं नाशय नाशय चतुरग्निवातान् अष्टादशशयान् रोगान् अष्टादशकुष्ठान् हन हन सर्वदोषं भञ्जय भञ्जय तत्सर्वं नाशय नाशय शोषय शोषय आकर्षय आकर्षय मम शत्रुं मारय मारय उच्चाटय उच्चाटय विद्वेषय विद्वेषय स्तंभय स्तंभय निवारय निवारय विघ्नं हन हन दह दह पच पच मथ मथ विध्वंसय विध्वंसय विद्रावय विद्रावय चक्रं गृहीत्वा शीघ्रमागच्छा गच्छ चक्रेण हन हन पाविद्यां छेदय छेदय 84 चेटकान् विस्फोटान् नाशय नाशय वातशुष्कदृष्टिसर्प सिंहव्याघ्रद्विपच्चतुष्पद् अपरे बाह्यं ताराभिः भव्यन्तरिक्षम् अन्यान्यव्यापिकेचित् देशकाल स्थान सर्वान् हन हन विद्युन्मेघ नदी पर्वत अष्टव्याधि सर्वस्थानानि रात्रिदिनं चौरान् वशय वशय सर्वोपद्रवनाशनाय परसैन्यं विदारय विदारय परचक्रं निवारय निवारय दह दह रक्षां कुरु कुरु। ॐ नमो भगवते ॐ नमो नारायणाय हुं फट् स्वाहा ठः ठः ॐ ह्रीं ह्रीं ॐ ह्रीं क्लीं भुवनेश्वर्याः श्रीं ॐ भैरवाय नमः। हरि ॐ उच्छिष्टदेव्यै नमः। डाकिनी सुमुखी देव्यै महापिशाचिनी ॐ ऐं ठः ठः ॐ चक्रिण्या अहं रक्षां कुरु कुरु सर्वव्याधिहरणी देव्यै नमो नमः। सर्वप्रकार बाधा शमनमरिष्ट निवारणं कुरु कुरु फट् श्रीं ॐ कुब्जिका देव्यै ह्रीं ठः स्वाहा शीघ्रमरिष्ट निवारणं कुरु कुरु शाम्बरी क्रीं ठः स्वाहा शारिकाभेदा महामाया पूर्णम् आयुः कुरु हेमवती मूलं रक्षा कुरु चामुण्डायै देव्यै शीघ्रं विघ्नं सर्वं वायुकफपित्तं रक्षां कुरु मन्त्रतन्त्रयन्त्रकवचग्रहपीडा नडतर पूर्वजन्मदोष नडतर यस्य जन्मदोष नडतर मातृदोष नडतर पितृदोष नडतर मारणमोहन उच्चाटन वशीकरण स्तंभन उन्मूलनं भूतप्रेत पिशाच जात जादू टोना शमनं कुरु सन्ति सरस्वत्यै कण्ठिका देव्यै गलविस्फोटकायै विक्षिप्तशमनं महानज्वरशयं कुरु स्वाहा। सर्वसामग्री भोगं सप्तदिवसं देहि देहि रक्षां कुरु क्षण क्षण अरिष्टनिवारणं दिवस प्रतिदिवस दुःखहरणं मङ्गलकरणं कार्यसिद्धिं कुरु कुरु। हरि ॐ श्रीरामचन्द्राय नमः। हरि ॐ भूर्भुवः स्वः चन्द्रतारा नवग्रह शेषनाग पृथ्वी देव्यै आकाशस्य सर्वारिष्टं निवारणं कुरु कुरु स्वाहा। ॐ ऐं ह्रीं श्रीं बटुकभैरवाय आपदुद्धारणाय सर्वविघ्ननिवारणाय मम रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं वासुदेवाय नमः। बटुकभैरवाय आपदुद्धारणाय मम रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्री विष्णु भगवान मम अपराध क्षमा कुरु कुरु सर्वविघ्नं विनाशय मम कामना पूर्णं कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं बटुकभैरवाय आपदुद्धारणाय सर्वविघ्ननिवारणाय मम रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं ॐ श्री दुर्गादेवी रुद्राणी सहिता रुद्रदेवता कालभैरवसः बटुकभैरवाय हनुमानसः मकरध्वजाय आपदुद्धारणाय मम सर्वदोषशमाय कुरु कुरु सकलविघ्नविनाशाय मम शुभमाङ्गलिककार्यसिद्धिं कुरु कुरु स्वाहा। एष विद्या माहात्म्यं च पुरा मया प्रोक्तं ध्रुवं शमक्रतो तु हन्त्येतान् सर्वाश्च बलिदानवाः। यः पुमान् पठते नित्यम् एतद् स्तोत्रं नित्यात्मना तस्य सर्वान् हि सन्ति यत्र दृष्टिगतं विषम् अन्यदृष्टिविषं चैव न देयं संक्रमे ध्रुवम्। संग्रामे धारयेत्येम्बे उत्पाता च विसंशयः द्रुतं सद्यं जयस्तस्य विघ्नस्तस्य न जायते। किमत्र बहुनोक्तेन सर्वसौभाग्यसम्पदा लभते नात्र सन्देहो नान्यथा वचनं भवेत्। गृहीतो यदि वा यत्नं बालानां विविधैरपि शीतं समुष्णतां याति उष्णः शीतमयो भवेत्। नान्यथा श्रुतये विद्या पठति कथितं मया भोजपत्रे लिखेद्यन्त्रं गोरोचनमयेन च। इमां विद्यां शिरो बद्ध्वा सर्वरक्षा करोतु मे। पुरुषस्याथवा नारी हस्ते बद्ध्वा विचक्षणः विद्रवन्ति प्रणश्यन्ति। धर्मस्तिष्ठति नित्यशः। सर्वशत्रुरधो यान्ति शीघ्रं ते च पलायनम्। ॐ गं गणपतये नमः। सर्वविघ्नविनाशाय सर्वारिष्टनिवारणाय सर्वसौख्यप्रदाय बालानां बुद्धिप्रदाय नानाप्रकारधनवाहनभूमिप्रदाय मनोवाञ्छितफलप्रदाय रक्षां कुरु कुरु स्वाहा। ॐ गुरवे नमः। ॐ श्रीकृष्णाय नमः। ॐ बलभद्राय नमः। ॐ श्रीरामाय नमः। ॐ हनुमते नमः। ॐ शिवाय नमः। ॐ जगन्नाथाय नमः। ॐ बद्रीनारायणाय नमः। ॐ श्री दुर्गादेव्यै नमः। ॐ सूर्याय नमः। ॐ चन्द्राय नमः। ॐ भौमाय नमः। ॐ बुधाय नमः। ॐ गुरवे नमः। ॐ भृगवे नमः। ॐ शनिश्चराय नमः। ॐ राहवे नमः। ॐ पुच्छानयकाय नमः। ॐ नवग्रह रक्षा कुरु कुरु नमः। ॐ मन्ये वरं हरिहरादय एव दृष्ट्वा द्रष्टेषु येषु हृदयस्थं त्वयं तोषमेति विविक्षतेन भवता भूयेन नान्या कस्मिन्मनोहरति नाथ भवान्तरेऽपि। ॐ नमो मणिभद्रे जय विजय पराजिते भद्रे लभ्यं कुरु कुरु स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सर्वविघ्नं शान्तं कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्री बटुकभैरवाय आपदुद्धारणाय महानश्यामस्वरूपाय दीर्घारिष्टविनाशाय नानाप्रकारभोगप्रदाय मम सर्वारिष्टं हन हन पच पच हर हर कच कच राजद्वारे जयं कुरु कुरु व्यवहारे लाभं वृद्धिं वृद्धिं रणे शत्रुन् विनाशय विनाशय पूर्णा आयुः कुरु कुरु स्त्री प्राप्तिं कुरु कुरु हुं फट् स्वाहा। ॐ नमो भगवते वासुदेवाय नमः। ॐ नमो भगवते विश्वमूर्तये नारायणाय श्रीपुरुषोत्तमाय रक्ष रक्ष युग्मदधिकं प्रत्यक्षं परोक्षं वा अजीर्णं पच पच विश्वमूर्तिकान् हन हन एकहनिकं द्वाहनिकं त्राहनिकं चतुर्हनिकं ज्वरं नाशय नाशय चतुरग्निवातान् अष्टादशशयान् रोगान् अष्टादशकुष्ठान् हन हन सर्वदोषं भञ्जय भञ्जय तत्सर्वं नाशय नाशय शोषय शोषय आकर्षय आकर्षय मम शत्रुं मारय मारय उच्चाटय उच्चाटय विद्वेषय विद्वेषय स्तंभय स्तंभय निवारय निवारय विघ्नं हन हन दह दह पच पच मथ मथ विध्वंसय विध्वंसय विद्रावय विद्रावय चक्रं गृहीत्वा शीघ्रमागच्छागच्छ चक्रेण हन हन पाविद्यां छेदय छेदय 84 चेटकान् विस्फोटान् नाशय नाशय वातशुष्कदृष्टिसर्प सिंहव्याघ्रद्विपच्चतुष्पद अपरे बाह्यं ताराभिः भव्यन्तरिक्षम् अन्यान्यव्यापि केचित् देशकाल स्थान सर्वान् हन हन विद्युन्मेघ नदी पर्वत अष्टव्याधि सर्वस्थानानि रात्रिदिनं चौरान् वशय वशय सर्वोपद्रवनाशनाय परसैन्यं विदारय विदारय परचक्रं निवारय निवारय दह दह रक्षां कुरु कुरु। ॐ नमो भगवते। ॐ नमो नारायणाय। हुं फट् स्वाहा। ठः ठः। ॐ ह्रीं ह्रीं। ॐ ह्रीं क्लीं भुवनेश्वर्याः श्रीं। ॐ भैरवाय नमः। हरि ॐ। उच्छिष्टदेव्यै नमः। डाकिनी सुमुखी देव्यै महापिशाचिनी। ॐ ऐं ठः ठः। ॐ चक्रिण्या अहं रक्षां कुरु कुरु सर्वव्याधिहरणी देव्यै नमो नमः। सर्वप्रकार बाधा शमनमरिष्ट निवारणं कुरु कुरु फट्। श्रीं ॐ कुब्जिका देव्यै ह्रीं ठः स्वाहा। शीघ्रमरिष्ट निवारणं कुरु कुरु। शाम्बरी क्रीं ठः स्वाहा। शारिकाभेदा महामाया पूर्णम् आयुः कुरु। हेमवती मूलं रक्षा कुरु। चामुण्डायै देव्यै शीघ्रं विघ्नं सर्वं वायुकफपित्तं रक्षां कुरु। मन्त्रतन्त्रयन्त्रकवचग्रहपीडा नडतर पूर्वजन्मदोष नडतर यस्य जन्मदोष नडतर मातृदोष नडतर पितृदोष नडतर मारणमोहन उच्चाटन वशीकरण स्तंभन उन्मूलनं भूतप्रेत पिशाच जात जादू टोना शमनं कुरु। सन्ति सरस्वत्यै कण्ठिका देव्यै गलविस्फोटकायै विक्षिप्तशमनं महानज्वरशयं कुरु स्वाहा। सर्वसामग्री भोगं सप्तदिवसं देहि देहि रक्षां कुरु। क्षण क्षण अरिष्टनिवारणं दिवस प्रतिदिवस दुःखहरणं मङ्गलकरणं कार्यसिद्धिं कुरु कुरु। हरि ॐ। श्रीरामचन्द्राय नमः। हरि ॐ। भूर्भुवः स्वः चन्द्रतारा नवग्रह शेषनाग पृथ्वी देव्यै आकाशस्य सर्वारिष्टं निवारणं कुरु कुरु स्वाहा। ॐ ऐं ह्रीं श्रीं बटुकभैरवाय आपदुद्धारणाय सर्वविघ्ननिवारणाय मम रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं वासुदेवाय नमः। बटुकभैरवाय आपदुद्धारणाय मम रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्री विष्णु भगवान मम अपराध क्षमा कुरु कुरु सर्वविघ्नं विनाशय मम कामना पूर्णं कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं बटुकभैरवाय आपदुद्धारणाय सर्वविघ्ननिवारणाय मम रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं ॐ श्री दुर्गादेवी रुद्राणी सहिता रुद्रदेवता कालभैरवसः बटुकभैरवाय हनुमानसः मकरध्वजाय आपदुद्धारणाय मम सर्वदोषशमाय कुरु कुरु सकलविघ्नविनाशाय मम शुभमाङ्गलिककार्यसिद्धिं कुरु कुरु स्वाहा। एष विद्या माहात्म्यं च पुरा मया प्रोक्तं ध्रुवं शमक्रतो तु हन्त्येतान् सर्वाश्च बलिदानवाः। यपुमान् पठते नित्यम् एतद् स्तोत्रं नित्यात्मना तस्य सर्वान् हि सन्ति यत्र दृष्टिगतं विषम् अन्यदृष्टिविषं चैव न देयं संक्रमे ध्रुवम्। संग्रामे धारयेत्येम्बे उत्पाता च विसंशयः द्रुतं सद्यं जयस्तस्य विघ्नस्तस्य न जायते। किमत्र बहुनोक्तेन सर्वसौभाग्यसम्पदा लभते नात्र सन्देहो नान्यथा वचनं भवेत्। गृहीतो यदि वा यत्नं बालानां विविधैरपि शीतं समुष्णतां याति उष्णः शीतमयो भवेत्। नान्यथा श्रुतये विद्या पठति कथितं मया भोजपत्रे लिखेद्यन्त्रं गोरोचनमयेन च। इमां विद्यां शिरो बद्ध्वा सर्वरक्षा करोतु मे। पुरुषस्याथवा नारी हस्ते बद्ध्वा विचक्षणः विद्रवन्ति प्रणश्यन्ति धर्मस्तिष्ठति नित्यशः। सर्वशत्रुरधो यान्ति शीघ्रं ते च पलायनम्। ॐ गं गणपतये नमः। सर्वविघ्नविनाशाय सर्वारिष्टनिवारणाय सर्वसौख्यप्रदाय बालानां बुद्धिप्रदाय नानाप्रकारधनवाहनभूमिप्रदाय मनोवाञ्छितफलप्रदाय रक्षां कुरु कुरु स्वाहा। ॐ गुरवे नमः। ॐ श्रीकृष्णाय नमः। ॐ बलभद्राय नमः। ॐ श्रीरामाय नमः। ॐ हनुमते नमः। ॐ शिवाय नमः। ॐ जगन्नाथाय नमः। ॐ बद्रीनारायणाय नमः। ॐ श्री दुर्गादेव्यै नमः। ॐ सूर्याय नमः। ॐ चन्द्राय नमः। ॐ भौमाय नमः। ॐ बुधाय नमः। ॐ गुरवे नमः। ॐ भृगवे नमः। ॐ शनिश्चराय नमः। ॐ राहवे नमः। ॐ पुच्छानयकाय नमः। ॐ नवग्रह रक्षा कुरु कुरु नमः। ॐ मन्ये वरं हरिहरादय एव दृष्ट्वा द्रष्टेषु येषु हृदयस्थं त्वयं तोषमेति विविक्षतेन भवता भूयेन नान्या कस्मिन्मनोहरति नाथ भवान्तरेऽपि। ॐ नमो मणिभद्रे जय विजय पराजिते भद्रे लभ्यं कुरु कुरु स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सर्वविघ्नं शान्तं कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्री बटुकभैरवाय आपदुद्धारणाय महानश्यामस्वरूपाय दीर्घारिष्टविनाशाय नानाप्रकारभोगप्रदाय मम सर्वारिष्टं हन हन पच पच हर हर कच कच राजद्वारे जयं कुरु कुरु व्यवहारे लाभं वृद्धिं वृद्धिं रणे शत्रुन् विनाशय विनाशय पूर्णा आयुः कुरु कुरु स्त्री प्राप्तिं कुरु कुरु हुं फट् स्वाहा। ॐ नमो भगवते वासुदेवाय नमः। ॐ नमो भगवते विश्वमूर्तये नारायणाय श्रीपुरुषोत्तमाय रक्ष रक्ष युग्मदधिकं प्रत्यक्षं परोक्षं वा अजीर्णं पच पच विश्वमूर्तिकान् हन हन एकहनिकं द्वाहनिकं त्राहनिकं चतुर्हनिकं ज्वरं नाशय नाशय चतुरग्निवातान् अष्टादशशयान् रोगान् अष्टादशकुष्ठान् हन हन सर्वदोषं भञ्जय भञ्जय तत्सर्वं नाशय नाशय शोषय शोषय आकर्षय आकर्षय मम शत्रुं मारय मारय उच्चाटय उच्चाटय विद्वेषय विद्वेषय स्तंभय स्तंभय निवारय निवारय विघ्नं हन हन दह दह पच पच मथ मथ विध्वंसय विध्वंसय विद्रावय विद्रावय चक्रं गृहीत्वा शीघ्रमागच्छागच्छ चक्रेण हन हन पाविद्यां छेदय छेदय 84 चेटकान् विस्फोटान् नाशय नाशय वातशुष्कदृष्टिसर्प सिंहव्याघ्रद्विपच्चतुष्पद अपरे बाह्यं ताराभिः भव्यन्तरिक्षम् अन्यान्यव्यापि केचित् देशकाल स्थान सर्वान् हन हन विद्युन्मेघ नदी पर्वत अष्टव्याधि सर्वस्थानानि रात्रिदिनं चौरान् वशय वशय सर्वोपद्रवनाशनाय परसैन्यं विदारय विदारय परचक्रं निवारय निवारय दह दह रक्षां कुरु कुरु। ॐ नमो भगवते ॐ नमो नारायणाय। हुं फट् स्वाहा। ठः ठः। ॐ ह्रीं ह्रीं ॐ ह्रीं क्लीं भुवनेश्वर्याः श्रीं ॐ भैरवाय नमः। हरि ॐ उच्छिष्टदेव्यै नमः। डाकिनी सुमुखी देव्यै महापिशाचिनी ॐ ऐं ठः ठः। ॐ चक्रिण्या अहं रक्षां कुरु कुरु सर्वव्याधिहरणी देव्यै नमो नमः। सर्वप्रकार बाधा शमनमरिष्ट निवारणं कुरु कुरु फट्। श्रीं ॐ कुब्जिका देव्यै ह्रीं ठः स्वाहा। शीघ्रमरिष्ट निवारणं कुरु कुरु। शाम्बरी क्रीं ठः स्वाहा। शारिकाभेदा महामाया पूर्णम् आयुः कुरु। हेमवती मूलं रक्षा कुरु। चामुण्डायै देव्यै शीघ्रं विघ्नं सर्वं वायुकफपित्तं रक्षां कुरु। मन्त्रतन्त्रयन्त्रकवचग्रहपीडा नडतर पूर्वजन्मदोष नडतर यस्य जन्मदोष नडतर मातृदोष नडतर पितृदोष नडतर मारणमोहन उच्चाटन वशीकरण स्तंभन उन्मूलनं भूतप्रेत पिशाच जात जादू टोना शमनं कुरु। सन्ति सरस्वत्यै कण्ठिका देव्यै गलविस्फोटकायै विक्षिप्तशमनं महानज्वरशयं कुरु स्वाहा। सर्वसामग्री भोगं सप्तदिवसं देहि देहि रक्षां कुरु। क्षण क्षण अरिष्टनिवारणं दिवस प्रतिदिवस दुःखहरणं मङ्गलकरणं कार्यसिद्धिं कुरु कुरु। हरि ॐ श्रीरामचन्द्राय नमः। हरि ॐ भूर्भुवः स्वः चन्द्रतारा नवग्रह शेषनाग पृथ्वी देव्यै आकाशस्य सर्वारिष्टं निवारणं कुरु कुरु स्वाहा। ॐ ऐं ह्रीं श्रीं बटुकभैरवाय आपदुद्धारणाय सर्वविघ्ननिवारणाय मम रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं वासुदेवाय नमः। बटुकभैरवाय आपदुद्धारणाय मम रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्री विष्णु भगवान मम अपराध क्षमा कुरु कुरु सर्वविघ्नं विनाशय मम कामना पूर्णं कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं बटुकभैरवाय आपदुद्धारणाय सर्वविघ्ननिवारणाय मम रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं ॐ श्री दुर्गा देवी रुद्राणी सहिता रुद्रदेवता कालभैरवसः बटुकभैरवाय हनुमानसः मकरध्वजाय आपदुद्धारणाय मम सर्वदोषशमाय कुरु कुरु सकलविघ्नविनाशाय मम शुभमाङ्गलिककार्यसिद्धिं कुरु कुरु स्वाहा। एष विद्या माहात्म्यं च पुरा मया प्रोक्तं ध्रुवं शमक्रतो तु हन्त्येतान् सर्वाश्च बलिदानवाः। यपुमान् पठते नित्यम् एतद् स्तोत्रं नित्यात्मना तस्य सर्वान् हि सन्ति यत्र दृष्टिगतं विषम् अन्यदृष्टिविषं चैव न देयं संक्रमे ध्रुवम्। संग्रामे धारयेत्येम्बे उत्पाता च विसंशयः द्रुतं सद्यं जयस्तस्य विघ्नस्तस्य न जायते। किमत्र बहुनोक्तेन सर्वसौभाग्यसम्पदा लभते नात्र सन्देहो नान्यथा वचनं भवेत्। गृहीतो यदि वा यत्नं बालानां विविधैरपि शीतं समुष्णतां याति उष्णः शीतमयो भवेत्। नान्यथा श्रुतये विद्या पठति कथितं मया भोजपत्रे लिखेद्यन्त्रं गोरोचनमयेन च। इमां विद्यां शिरो बद्ध्वा सर्वरक्षा करोतु मे। पुरुषस्याथवा नारी हस्ते बद्ध्वा विचक्षणः विद्रवन्ति प्रणश्यन्ति धर्मस्तिष्ठति नित्यशः। सर्वशत्रुरधो यान्ति। शीघ्रं ते च पलायनम्। ॐ गं गणपतये नमः। सर्वविघ्नविनाशाय सर्वारिष्टनिवारणाय सर्वसौख्यप्रदाय बालानां बुद्धिप्रदाय नानाप्रकारधनवाहनभूमिप्रदाय मनोवाञ्छितफलप्रदाय रक्षां कुरु कुरु स्वाहा। ॐ गुरवे नमः। ॐ श्रीकृष्णाय नमः। ॐ बलभद्राय नमः। ॐ श्रीरामाय नमः। ॐ हनुमते नमः। ॐ शिवाय नमः। ॐ जगन्नाथाय नमः। ॐ बद्रीनारायणाय नमः। ॐ श्री दुर्गादेव्यै नमः। ॐ सूर्याय नमः। ॐ चन्द्राय नमः। ॐ भौमाय नमः। ॐ बुधाय नमः। ॐ गुरवे नमः। ॐ भृगवे नमः। ॐ शनिश्चराय नमः। ॐ राहवे नमः। ॐ पुच्छानयकाय नमः। ॐ नवग्रह रक्षा कुरु कुरु नमः। ॐ मन्ये वरं हरिहरादय एव दृष्ट्वा द्रष्टेषु येषु हृदयस्थं त्वयं तोषमेति विविक्षतेन भवता भूयेन नान्या कस्मिन्मनोहरति नाथ भवान्तरेऽपि। ॐ नमो मणिभद्रे जय विजय पराजिते भद्रे लभ्यं कुरु कुरु स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सर्वविघ्नं शान्तं कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्री बटुकभैरवाय आपदुद्धारणाय महानश्यामस्वरूपाय दीर्घारिष्टविनाशाय नानाप्रकारभोगप्रदाय मम सर्वारिष्टं हन हन पच पच हर हर कच कच राजद्वारे जयं कुरु कुरु व्यवहारे लाभं वृद्धिं वृद्धिं रणे शत्रुन् विनाशय विनाशय पूर्णा आयुः कुरु कुरु स्त्री प्राप्तिं कुरु कुरु हुं फट् स्वाहा। ॐ नमो भगवते वासुदेवाय नमः। ॐ नमो भगवते विश्वमूर्तये नारायणाय श्रीपुरुषोत्तमाय रक्ष रक्ष युग्मदधिकं प्रत्यक्षं परोक्षं वा अजीर्णं पच पच विश्वमूर्तिकान् हन हन एकहनिकं द्वाहनिकं त्राहनिकं चतुर्हनिकं ज्वरं नाशय नाशय चतुरग्निवातान् अष्टादशशयान् रोगान् अष्टादशकुष्ठान् हन हन सर्वदोषं भञ्जय भञ्जय तत्सर्वं नाशय नाशय शोषय शोषय आकर्षय आकर्षय मम शत्रुं मारय मारय उच्चाटय उच्चाटय विद्वेषय विद्वेषय स्तंभय स्तंभय निवारय निवारय विघ्नं हन हन दह दह पच पच मथ मथ विध्वंसय विध्वंसय विद्रावय विद्रावय चक्रं गृहीत्वा शीघ्रमागच्छागच्छ चक्रेण हन हन पाविद्यां छेदय छेदय 84 चेटकान् विस्फोटान् नाशय नाशय वातशुष्कदृष्टिसर्प सिंहव्याघ्रद्विपच्चतुष्पद अपरे बाह्यं ताराभिः भव्यन्तरिक्षम् अन्यान्यव्यापि केचित् देशकाल स्थान सर्वान् हन हन विद्युन्मेघ नदी पर्वत अष्टव्याधि सर्वस्थानानि रात्रिदिनं चौरान् वशय वशय सर्वोपद्रवनाशनाय परसैन्यं विदारय विदारय परचक्रं निवारय निवारय दह दह रक्षां कुरु कुरु। ॐ नमो भगवते ॐ नमो नारायणाय हुं फट् स्वाहा। ठः ठः। ॐ ह्रीं ह्रीं ॐ ह्रीं क्लीं भुवनेश्वर्याः श्रीं ॐ भैरवाय नमः। हरि ॐ उच्छिष्टदेव्यै नमः। डाकिनी सुमुखी देव्यै महापिशाचिनी ॐ ऐं ठः ठः। ॐ चक्रिण्या अहं रक्षां कुरु कुरु सर्वव्याधिहरणी देव्यै नमो नमः। सर्वप्रकार बाधा शमनमरिष्ट निवारणं कुरु कुरु फट्। श्रीं ॐ कुब्जिका देव्यै ह्रीं ठः स्वाहा। शीघ्रमरिष्ट निवारणं कुरु कुरु। शाम्बरी क्रीं ठः स्वाहा। शारिकाभेदा महामाया पूर्णम् आयुः कुरु। हेमवती मूलं रक्षा कुरु। चामुण्डायै देव्यै शीघ्रं विघ्नं सर्वं वायुकफपित्तं रक्षां कुरु। मन्त्रतन्त्रयन्त्रकवचग्रहपीडा नडतर पूर्वजन्मदोष नडतर यस्य जन्मदोष नडतर मातृदोष नडतर पितृदोष नडतर मारणमोहन उच्चाटन वशीकरण स्तंभन उन्मूलनं भूतप्रेत पिशाच जात जादू टोना शमनं कुरु। सन्ति सरस्वत्यै कण्ठिका देव्यै गलविस्फोटकायै विक्षिप्तशमनं महानज्वरशयं कुरु स्वाहा। सर्वसामग्री भोगं सप्तदिवसं देहि देहि रक्षां कुरु। क्षण क्षण अरिष्टनिवारणं दिवस प्रतिदिवस दुःखहरणं मङ्गलकरणं कार्यसिद्धिं कुरु कुरु। हरि ॐ श्रीरामचन्द्राय नमः। हरि ॐ भूर्भुवः स्वः चन्द्रतारा नवग्रह शेषनाग पृथ्वी देव्यै आकाशस्य सर्वारिष्टं निवारणं कुरु कुरु स्वाहा। ॐ ऐं ह्रीं श्रीं बटुकभैरवाय आपदुद्धारणाय सर्वविघ्ननिवारणाय मम रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं वासुदेवाय नमः। बटुकभैरवाय आपदुद्धारणाय मम रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्री विष्णु भगवान मम अपराध क्षमा कुरु कुरु। सर्वविघ्नं विनाशय मम कामना पूर्णं कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं बटुकभैरवाय आपदुद्धारणाय सर्वविघ्ननिवारणाय मम रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं ॐ श्री दुर्गादेवी रुद्राणी सहिता रुद्रदेवता कालभैरवसः बटुकभैरवाय हनुमानसः मकरध्वजाय आपदुद्धारणाय मम सर्वदोषशमाय कुरु कुरु सकलविघ्नविनाशाय मम शुभमाङ्गलिककार्यसिद्धिं कुरु कुरु स्वाहा। एष विद्या माहात्म्यं च पुरा मया प्रोक्तं ध्रुवं शमक्रतो तु हन्त्येतान् सर्वाश्च बलिदानवाः। यपुमान् पठते नित्यम् एतद् स्तोत्रं नित्यात्मना तस्य सर्वान् हि सन्ति यत्र दृष्टिगतं विषम् अन्यदृष्टिविषं चैव न देयं संक्रमे ध्रुवम्। संग्रामे धारयेत्येम्बे उत्पाता च विसंशयः द्रुतं सद्यं जयस्तस्य विघ्नस्तस्य न जायते। किमत्र बहुनोक्तेन सर्वसौभाग्यसम्पदा लभते नात्र सन्देहो नान्यथा वचनं भवेत्। गृहीतो यदि वा यत्नं बालानां विविधैरपि शीतं समुष्णतां याति उष्णः शीतमयो भवेत्। नान्यथा श्रुतये विद्या पठति कथितं मया भोजपत्रे लिखेद्यन्त्रं गोरोचनमयेन च। इमां विद्यां शिरो बद्ध्वा सर्वरक्षा करोतु मे। पुरुषस्याथवा नारी हस्ते बद्ध्वा विचक्षणः विद्रवन्ति प्रणश्यन्ति धर्मस्तिष्ठति नित्यशः। सर्वशत्रुरधो यान्ति शीघ्रं ते च पलायनम्। ॐ गं गणपतये नमः। सर्वविघ्नविनाशाय सर्वारिष्टनिवारणाय सर्वसौख्यप्रदाय बालानां बुद्धिप्रदाय नानाप्रकारधनवाहनभूमिप्रदाय मनोवाञ्छितफलप्रदाय रक्षां कुरु कुरु स्वाहा। ॐ गुरवे नमः। ॐ श्रीकृष्णाय नमः। ॐ बलभद्राय नमः। ॐ श्रीरामाय नमः। ॐ हनुमते नमः। ॐ शिवाय नमः। ॐ जगन्नाथाय नमः। ॐ बद्रीनारायणाय नमः। ॐ श्री दुर्गादेव्यै नमः। ॐ सूर्याय नमः। ॐ चन्द्राय नमः। ॐ भौमाय नमः। ॐ बुधाय नमः। ॐ गुरवे नमः। ॐ भृगवे नमः। ॐ शनिश्चराय नमः। ॐ राहवे नमः। ॐ पुच्छानयकाय नमः। ॐ नवग्रह रक्षा कुरु कुरु नमः। ॐ मन्ये वरं हरिहरादय एव दृष्ट्वा द्रष्टेषु येषु हृदयस्थं त्वयं तोषमेति विविक्षतेन भवता भूयेन नान्या कस्मिन्मनोहरति नाथ भवान्तरेऽपि। ॐ नमो मणिभद्रे जय विजय पराजिते भद्रे लभ्यं कुरु कुरु स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सर्वविघ्नं शान्तं कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्री बटुकभैरवाय आपदुद्धारणाय महानश्यामस्वरूपाय दीर्घारिष्टविनाशाय नानाप्रकारभोगप्रदाय मम सर्वारिष्टं हन हन पच पच हर हर कच कच राजद्वारे जयं कुरु कुरु व्यवहारे लाभं वृद्धिं वृद्धिं रणे शत्रुन् विनाशय विनाशय पूर्णा आयुः कुरु कुरु स्त्री प्राप्तिं कुरु कुरु हुं फट् स्वाहा। ॐ नमो भगवते वासुदेवाय नमः। ॐ नमो भगवते विश्वमूर्तये नारायणाय श्रीपुरुषोत्तमाय रक्ष रक्ष युग्मदधिकं प्रत्यक्षं परोक्षं वा अजीर्णं पच पच विश्वमूर्तिकान् हन हन एकहनिकं द्वाहनिकं त्राहनिकं चतुर्हनिकं ज्वरं नाशय नाशय चतुरग्निवातान् अष्टादशशयान् रोगान् अष्टादशकुष्ठान् हन हन सर्वदोषं भञ्जय भञ्जय तत्सर्वं नाशय नाशय शोषय शोषय आकर्षय आकर्षय मम शत्रुं मारय मारय उच्चाटय उच्चाटय विद्वेषय विद्वेषय स्तंभय स्तंभय निवारय निवारय विघ्नं हन हन दह दह पच पच मथ मथ विध्वंसय विध्वंसय विद्रावय विद्रावय चक्रं गृहीत्वा शीघ्रमागच्छागच्छ चक्रेण हन हन पाविद्यां छेदय छेदय 84 चेटकान् विस्फोटान् नाशय नाशय वातशुष्कदृष्टिसर्प सिंहव्याघ्रद्विपच्चतुष्पद अपरे बाह्यं ताराभिः भव्यन्तरिक्षम् अन्यान्यव्यापि केचित् देशकाल स्थान सर्वान् हन हन विद्युन्मेघ नदी पर्वत अष्टव्याधि सर्वस्थानानि रात्रिदिनं चौरान् वशय वशय सर्वोपद्रवनाशनाय परसैन्यं विदारय विदारय परचक्रं निवारय निवारय दह दह रक्षां कुरु कुरु। ॐ नमो भगवते ॐ नमो नारायणाय हुं फट् स्वाहा ठः ठः। ॐ ह्रीं ह्रीं। ॐ ह्रीं क्लीं भुवनेश्वर्याः श्रीं ॐ भैरवाय नमः। हरि ॐ उच्छिष्टदेव्यै नमः। डाकिनी सुमुखी देव्यै महापिशाचिनी ॐ ऐं ठः ठः ॐ चक्रिण्या अहं रक्षां कुरु कुरु सर्वव्याधिहरणी देव्यै नमो नमः। सर्वप्रकार बाधा शमनमरिष्ट निवारणं कुरु कुरु फट्। श्रीं ॐ कुब्जिका देव्यै ह्रीं ठः स्वाहा शीघ्रमरिष्ट निवारणं कुरु कुरु। शाम्बरी क्रीं ठः स्वाहा शारिकाभेदा महामाया पूर्णम् आयुः कुरु। हेमवती मूलं रक्षा कुरु। चामुण्डायै देव्यै शीघ्रं विघ्नं सर्वं वायुकफपित्तं रक्षां कुरु। मंत्रतंत्र यंत्र कवच ग्रह पीड़ा नडतर पूर्व जन्म दोष नडतर यस्य जन्म दोष नडतर मातृदोष नडतर पितृदोष नडतर मारण मोहन उच्चाटन वशीकरण स्तंभन उन्मूलनम भूत प्रेत पिशाच जात जादू टोना शमनं कुरु। सन्ति सरस्वत्यै कंठिका देव्यै गलविस्फोटकायै विक्षिप्त शमनं महान ज्वरशयं कुरु स्वाहा। सर्वसामग्री भोगं सप्तदिवसं देहि देहि रक्षां कुरु। क्षण क्षण अरिष्ट निवारणं दिवस प्रतिदिवस दुःखहरणं मंगलकरणं कार्यसिद्धिं कुरु कुरु। हरि ओम श्रीरामचंद्राय नमः। हरि ओम भूर्भुवः स्वः चंद्रतारा नवग्रह शेषनाग पृथ्वी देव्यै आकाशस्य सर्वारिष्टं निवारणं कुरु कुरु स्वाहा। ॐ ऐं ह्रीं श्रीं बटुकभैरवाय आपदुद्धारणाय सर्वविघ्ननिवारणाय मम रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं वासुदेवाय नमः। बटुकभैरवाय आपदुद्धारणाय मम रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्री विष्णु भगवान मम अपराध क्षमा कुरु कुरु सर्वविघ्नं विनाशय मम कामना पूर्णं कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं बटुकभैरवाय आपदुद्धारणाय सर्वविघ्ननिवारणाय मम रक्षां कुरु कुरु स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं ॐ श्री दुर्गादेवी रुद्राणी सहिता रुद्रदेवता कालभैरवसः बटुकभैरवाय हनुमानसः मकरध्वजाय आपदुद्धारणाय मम सर्वदोषशमाय कुरु कुरु सकलविघ्नविनाशाय मम शुभमाङ्गलिककार्यसिद्धिं कुरु कुरु स्वाहा। एष विद्या माहात्म्यं च पुरा मया प्रोक्तं ध्रुवं शमक्रतो तु हन्त्येतान् सर्वाश्च बलिदानवाः। यपुमान् पठते नित्यम् एतद् स्तोत्रं नित्यात्मना तस्य सर्वान् हि सन्ति यत्र दृष्टिगतं विषम् अन्यदृष्टिविषं चैव न देयं संक्रमे ध्रुवम्। संग्रामे धारयेत्येम्बे उत्पाता च विसंशयः द्रुतं सद्यं जयस्तस्य विघ्नस्तस्य न जायते। किमत्र बहुनोक्तेन सर्वसौभाग्यसम्पदा लभते नात्र सन्देहो नान्यथा वचनं भवेत्। गृहीतो यदि वा यत्नं बालानां विविधैरपि शीतं समुष्णतां याति उष्णः शीतमयो भवेत्। नान्यथा श्रुतये विद्या पठति कथितं मया भोजपत्रे लिखेद्यन्त्रं गोरोचनमयेन च। इमां विद्यां शिरो बद्ध्वा सर्वरक्षा करोतु मे। पुरुषस्याथवा नारी हस्ते बद्ध्वा विचक्षणः विद्रवन्ति प्रणश्यन्ति धर्मस्तिष्ठति नित्यशः। सर्वशत्रुरधो यान्ति शीघ्रं ते च पलायनम्। श्री सर्वारिष्ट निवारण स्तोत्रम् श्री सर्वेभ्यो देवी देवताभ्योऽर्पणमस्तु। ॐ श्री सर्वदेवी देवताभ्यो नमः। ॐ श्री त्र्यंशत्कोटि देवी देवताभ्यो नमः।